शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जलशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। स्फुरद्धनुर्निस्वन तद्धनाशुग पुरध्वनुर्निस्वनदन्नतद्वनाशुग अह, स्फुरद्धनुर्निस्वन तद्घनाशुग तद्घनाशुग घनाशुग स्फुरद्धनुर्निस्वनतद् न तद्घनाशुग स्फुरद्धनुर्विश्व न तद्घनाशुग प्रगल्भवृष्टिव्ययितस्य सङ्गरे व्यतितस्य व्ययितस्य व्ययितस्य सङ्गरे प्रगल्भवृष्टिव्ययितस्य सङ्गरे निजस्य तेजशिखिनः परश्यताः निजस्य तेजस्विनः पराशता परश्यताः पराशता शताः निजस्य तेजशिखिनः पराशताः परश्यताः परशताः वितेनुरङ्गारमिवायशः परे वितेनुरङ्गारमिवायशः परे वितेनुरङ्गारमि वितेनुरङ्गारमिवाशय वायशः परे आ, स्फु स्फु आ, स्फुरद्धनुः आ, नितद्घनाशुग एकमेव पदं सर्वं स्फुरद्धनुर्निस्वन तद्घनाशुगप्रगल्भवृष्टिव्ययितस्य आ, स्फुरत् आ स्फुरद् स्फुरद्धनुर्निस्वनतद्घनाशुक प्रगल्भवृष्टिव्ययितस्य सङ्गरे निजस्य ते तेजशिखिनः परश्यताः हम्म, वितेनुरङ्गार् वितेनुः वितेनुः आ, अङ्गारम् इव हम्म, आ, वितेनुः अङ्गारम् इव आय अयशः अयशः परे परे वितेनुः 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 नाम आ, विस्तारं कृतवन्तः विस्तारं कृतवन्तः हम्म, कः विस्तारं कृतवन्तः ते अत्र नलः इति न न न न आ, पश्य तेजशिखिनः परे परश्यताः परे परे हम्म, परे वितेनुः इत्युक्ते द्विवचने अस्ति वा परे न न वितात किं ततात तेन तुः तेनुः इति बहुवचने तेनु बहुवचने एव एवं अस्तु परे इति बहुवचनं खलु परे इति बहुवचनं परः परौ परे सर्वनामशब्दः ओ एतत् एषा सर्वे सर्वे वत् सर्वे सर्वे सर्वैव परे वितेनुः इत्युक्ते अन्ये आ, अन्ये नाम अत्र प्रकृते शत्रवः इत्यर्थः आ, शत्रवः परे इत्यस्य पदस्य विशेषणानि एव एते तेजशिखिनः न न न न न आ, परे इत्यस्य भवति परश्यताः
परश्शताः। परश्शताः परे। हम्म। परश्शताः परे वितेनुः। हम्म आम, हम्म इव किमिव अंगारमिव। अंगारमिव किं वितेनुः। अंगारमिव किं वितेनुः अयशः आ, वितेनुः। अंगारमिव अयशः वितेनुः। हाँ, आ, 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 तु- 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 कस्य अंगारमिव। हम्म, एतत् समस्तपदं यत् न तस्य तस्य विशेष्यं भवति निजस्य। निजस्य अस्तु। निजस्य न न न न, क्षम्यताम्। आ, तेजस्शिखिनः। तेजस्शिखिनः तेजस्शिखिनः अंगारमिव। अस्य तेजस्शिखिनः तेजस्शिखिनः अंगारम्। निजस्य तेजस्शिखिनः। निजस्य तेजस्शिखिनः। असम्भूतस्य पुनः स्फुरद्धनुर् किं स्फुरद्धनुर् धनुर्निस्व निस्वन तद्घनाशुग प्रगल्भ व्यष्टिव्ययुतस्य प्रगल्भ वृष्टिव्ययुतस्य तस्य निजस्य तेजस्शिखिनः अंगारमिव अयशः वितेनुः। कुत्र युद्धे संगरे। संगरे तर्हि संगरे परश्यताः परे स्फुरद्धनुर्निस्वन तद्घनाशुग प्रगल्भ वृष्टिव्ययुतस्य निजस्य तेजस्शिखिनः अंगारमिव अयशः वितेनुः। हम्म संगरे हम्म परश्शताः परे हम्म किं स्फुरद्धनुर्निस्व निस्वनतद्घनाशुगप्रगल्भवृष्टिव्ययितस्य हम्म निजस्य तेजस्खिनः हम्म अङ्गारमिव वितेनुः। हम्म हम्म। पूर्वस्मिन् श्लोके सैन्यबलस्य तत् अस्मिन्नपि श्लोके तदेव आम् नाम इदानीं सैन्यबलस्य एव न पूर्वं तु सैन्यबलं नाम एकैकः अपि श्लोकः पूर्वस्मात् श्लोकात् अष्टौ श्लोकाः प्रायः तत्र सप्तश्लोकैः उपम् नाम आम् अष्टमश्लोकात् सप्तश्लोकैः नाम पञ्चदशश्लोकपर्यन्तमपि आम् विभिन्नरीत्या नलस्य पराक्रमः वर्ण्यते। एकं तु हम्म, आसीत् पूर्वस्मिन् श्लोके किं सैन्यस्य महत्त्वम् उक्त्वा आम् प्रकृते तस्य स्वस्य पराक्रमं कीदृशम् इति चेत् युद्धे नाम संगरे युद्धे परश्शताः नाम शतात् परः परश्शताः। शतात् परः नाम किं शत अपेक्षया अधिकम् इत्यर्थः। नाम हम्म, अनेके परश्शताः शत्रवः। परश्शताः परे परे नाम प्रकृते शत्रवः। परशब्दः शत्रुवाचकः। तर्हि अनन्ताः ये शत्रवः ते सर्वेपि अंगारमिव अयशः प्रपेदिरे नाम विस्तारितवन्तः इदमादौ ज्ञातव्यम्। सर्वेपि ते इदानीं तेजस्शिखिनः अंगारमिव उपमानं किमस्ति इत्युक्तौ अग्निः तेजस्शिखी खलु। शिखी नाम किं आम् स्फुटतया तत्र बहिः ज्ञायते। शिखं शिखा नाम तद् नाम आम् शिखा इति प्रकृते लिङ्गं चिह्नम् इत्यपि स्वीकर्तुं शक्यते। तेजस्शिखिनः नाम अग्निः ज्वलत् भवति चेत् सम्यक् भवति वा अंगारमिव भवति चेत् सम्यक् भवति वा। अंगारं नाम ज्ञायते। अंगारम् इंगालम् अंगारं नाम कोल् बोग्गु। आम् तर्हि वस्तुगत्या किमस्ति तेजस्शिखिनः इदं यद् रूपम् अंगारमिव नाम तत्र स्फुरत् ज्वाला न भवति खलु केवलं तत्र किञ्चिदिव अग्निः भवति। तर्हि तत् किम् इत्युक्तौ ज्वालातः तस्य किञ्चिदिव अग्निविशिष्ट अंगारसदृशरूपं यदस्ति तत् न्यूनं रूपम् आम् इन्फीरियर् न्यूनम् इत्यस्य। आम् तर्हि तेषां प्रतापः तेजः इव तत् अंगारमिव जातम्।
हाँ। तर्हि तदेव अयशः। नाम तेषां यत् शिखा अस्ति, तेजशिखा यदस्ति तत् तेषां प्रतापस्य मेटफर्, रूपकम्। हम्म। तदिदानीम् अङ्गाररूपेण जातं चेत् तत्तेषाम् अयशः, अपकीर्ति। क्षत्रियाणां कीर्तिः केन भवति? धनेन भवति वा शौर्येण भवति वा इत्युक्तौ शौर्येण भवति। इदानीं शौर्येण। हाँ। पश्यतु, ब्राह्मणानां ज्ञानेन महत्त्वं, वैश्याणां धनेन महत्त्वं, हा, शूद्राणां बलेन महत्त्वं, हा, क्षत्रियाणां शौर्येण महत्त्वं। तस्य हाँ। कियत् शौर्यमस्ति। बलं नाम किं? बलं नाम देहदार्ढ्यमात्रं। प्रतापः तदतिरिच्य वर्तते। प्रतापः इति वेलर्, शौर्यं यदस्ति, तर्हि तद् तेषां मुख्यं भवति। तस्य धनं कियद्वा भवतु, तस्य राज्यं कियद् विस्तृतं वा भवतु, तस्य शौर्यं नास्ति चेत् सः क्षत्रियः क्षत्रियेषु न परिगणितः भवति। हम्म। इदम् अस्माभिः किं महाभारतादिष्वपि अ, दुर्योधनस्य पुत्रः कः अस्ति? तत्र मायाबजार् मध्ये आगच्छति खलु। किमपि नाम अस्ति। आ, आ, किं सः किमपि अस्ति तस्य, दुर्योधनस्य पुत्रः। ककारेण आ, आगच्छति। कुमारः इति आगच्छति किमपि। आ, आमां। सः शौर्यवान् न तथा न प्रदर्शितः। तत् कथमिति महाभारते द्रष्टव्यम्। यदि तस्य, तर्हि दुर्योधनश्चेत् किं? दुर्योधनस्तु सर्वस्य किं, सा तु किं चक्रवर्ती अस्ति, उत्तमकुमारः। उत्तम उत्तमकुमारः। उत्तमकुमारः नाम्नि उत्तमत्वमस्ति। तावतापि सः तथा नाम किं शौर्यवान् न। तर्हि तस्य कियद्वा राज्यं भवतु, तत्तु तत् यशःकरं नास्ति तस्य शौर्याभावात्। तर्हि प्रकृते अपि इदमादौ ज्ञातव्यं यत् तेजस्शिखिनः अङ्गारमिव अयशः नाम किम् इत्युक्तौ, राज्ञां यदि शौर्यम् अन्येन केनचित् बलेन यदि अपनोदितं स्यात्, नाम न्यूनीकृतं भवति चेत् तत्तेषाम् अयशः। इदानीम् अग्नेः न्यूनीकरणं तेन भवति, जलेन भवति। आम्। जलेन भवति। तर्हि तज्जलं किम्? केन जलेन तत् न्यूनीकृतम् इति चेत् अस्य अ, किं धनुषः निःसृत शरवर्षात्, शरवृष्ट्या इति। नलस्य आम्। धनुषः ये शराः आगताः, तादृशशररूप प्रगल्भवृष्ट्या एतेषां तेजश्शिखानां व्ययनं जातं। व्यतितं नाम किं? निर्वापितं, निर्वापितः अग्निः। नाम अत्र उच्यते स्फुरत् धनुः धनुस्वन। धनुः इति भिन्नं, स्वनमिति धनुस्वन। किं धनुषः यत् स्वनं, स्वनं नाम किं? शब्दः। नाम धनुःशब्दः कदा आगच्छति इत्युक्तौ, यदा ततः शरः निर्मुक्तः भवति चेत् तदा धनुस्वनम् आगच्छति। तद् अत्यन्तं स्फुरत्। स्फुरत् नाम उत्कृष्टं, नाम प्रसृतं। तादृश प्रसृत अथवा प्रसरत् यत् धनुस्वन विशिष्टः यः, तत् सः नाम कः? सः नलः। नाम स्फुरत् आम्। धनुर्निस्वनः यः नलः, तस्य नलस्य नलः एव घनः। घनः नाम मेघः। नाम हम्म। इदानीं मेघः अपि यदा वर्षति तदा किं भवति? शब्दः आगच्छति। आम्। आम्। शब्दः आगच्छति ततः, तर्हि तत्र मेघः एव धनुः, ततः शब्दः आगच्छति, तर्हि तस्मात् किं निर्गच्छति? वृष्टिर्निर्गच्छति। हम्म। प्रकृते वृष्टिः नाम केषाम्? आशुगप्रगल्भवृष्टि। तद्घन आशुगप्रगल्भवृष्टि, तद्घन, तद् नाम सः एव घनः। तादृश नलः एव घनः। तस्मात् घनात्, नलात्मकात् घनात् आशुगाः, आशुगानां नाम किम्? आशु नाम वेगेन गच्छन्ति ये, ते वेगेन गच्छति। आशुगाः।
तर्हि आशुगः नाम किं? प्रकृते शराः। यदि वृष्टिं स्वीकुर्मश्चेत् वेगः, वेगविशिष्टः वायुः इत्यभिप्रायः। द्वयमपि हम्म, द्रष्टव्यमत्र। हा। तर्हि वेग नाम तादृश शर नाम आशुग नाम शराणां यत् प्रगल्भवृष्टिरस्ति, शराणाम् उद्धृतवृष्ट्या नाम नलस्य स्फुरत् धनुर्निस्वन विशिष्ट नलस्य शरात् ये आशुगाः शराः, शराणां येषाम् आशुगानां शराणां प्रगल्भवृष्टिः, या प्रगल्भवृष्टिः नाम उद्धृतवृष्टिः, तादृशवृष्ट्या व्ययितः, व्ययितस्य तादृशवृष्ट्या निर्वापितस्य निजस्य नाम स्वस्य नाम शत्रोः ये शत्रोः अयशः वितेनुः, शत्रोः यत् अयशः तस्य किं प्रसारणं कृतवन्तः स्वयमेव शत्रवः, तेषाम् अयशः कीदृशमस्ति? तेजश्शिखिनः अङ्गारमिव अस्ति। तेजश्शिखिनः नाम अग्नेः अङ्गारमिव अस्ति। नाम अग्नेः यदा निर्वापः भवति वृष्ट्या, तदा तद् यथा वा तिष्ठति तद्वदेतेषां प्रतापः सर्वोऽपि, एतेषां नाम शत्रूणां प्रतापः सर्वोऽपि नलस्य शरवृष्ट्या इदानीम् इदं न्यूनीकृतं, तेन तेषां अयशः प्रकाशितं भवति। तेन अन्येषाम् अयशः प्रकाशितं कस्मात्? नलवशात् चेत् तर्हि नलस्य कीर्तिः, नलस्य यशः। तर्हि आम्, एतादृशं तस्य इदानीं पश्यतु, वस्तुगत्या अत्र क्वापि नलवाचकशब्दः मुख्यतया नैव दृश्यते। तत् कथमस्ति? शत्रवः एव स्वीय अयशः ते प्रकाशयन्तः सन्ति, विस्तारयन्तः सन्ति इति वदन्ति। हम्म, मध्ये क्वचित् आगतं नलः आगतः, किन्तु अत्र किं नलस्य औत्कृष्ट्यम् अत्र उच्यते, साक्षात् नलस्य औत्कृष्ट्यं न उच्यते। इदानीं पश्यतु, साक्षात् वक्तुं शक्यते खलु, नलस्य आम्, किं शरवृष्ट्या अन्येषां सर्वेषामपि प्रतापस्य अस्तमयः दृश्यते, तेन नलस्य कीर्तिः कीदृशी इति ज्ञायते इत्यपि वक्तुं शक्यते। किन्तु तथा आम्, तथात्र नोक्तं। नाम the way that he is communicating, the poet, it is so complicated yet beautiful. इत्युक्ते अत्र शरवर्षात् इत्युक्ते अत्र अग्नेः अपि उपमानः अस्ति। Oh. तदर्थं सर्वं भवति। This can आम्, be a direct communication also खलु। आम्, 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 नाम नलः एव तत्र मुख्यतया, नलः स्वस्य किं प्रतापं प्रकटयति, स्वस्य प्रतापम् एवं रूपेण प्रदर्शयति इत्यपि वक्तुं शक्यते खलु। किन्तु कुत्रापि आम्, नलः इति मुख्यतया नलः तत्र न स्वीकृत्य आगतः। तत्र उच्यते शत्रवः एव। कर्ता कः? अयशः किं विस्तारे नाम अयशः प्रचारे के कर्तारः? शत्रवः एव स्वयं कर्तारः। आम्, शत्रवः एव स्वयं स्वीयम् अयशः प्रकाशयन्तः सन्ति, किं प्रचारं कुर्वन्तः सन्ति इति प्रकृते उक्तम्। हम्म, So the way you are communicating is, the whole narration changes. इदानीं पश्यतु, इदानीम् as we are having this युद्धवातावरणम् अत्र अस्ति, आम्, आम्, you can have a press briefing saying about your greatness, how your armed forces have fought. There can be another way also saying that how your enemies are decimated and they themselves are being propagating their failure. It is not me because of my this thing. They themselves see these proofs and ayashah tesham ayashah swayameva asti tat kasmad asmakam vashat. हम्म, But you are putting focus on your enemies. You are not putting focus on yourself, because your greatness will
why they were not able to, why they were decimated, by whose power that they were decimated by our power. But you are putting your focus solely on the failure of the your enemies. So there can be two focuses. There can be a focus upon your greatness, there can be a focus upon the losses of your enemies. So if you put your focus on your losses of your enemies, then that will be more this thing. And afterwards, obviously, they will think, why were they whom were they fighting with? They were fighting with us. So we were the reason for their loss. So that can be conveyed indirectly also. हाँ The power of communication. कथं हम्म वक्तुं शक्यते? एकः एव विषयः, अयमेव विषयः साक्षादपि वक्तुं शक्यते, तत्रापि इदं सर्वमपि आनेतुं शक्यते। तथापि एवं रीत्या कथनेन द ब्यूटी ऑफ कम्युनिकेशन। आ, धनुश्च स्फुरत् निस्वनश्च धनुर्निस्वनौ। हाँ आ, धनुर् ध, एकवारं पुनः वदति वा? धनुः, धनुश्च निस्वनञ्च अथवा हाँ धन धनुर्निस्वनौ, निस्वनः। तर्हि धनुश्च निस्वनश्च धनुर्निस्वनौ इति द्वन्द्वम्। स्फुरन्तौ धनुश्च निस्वनश्च आ, धनुर्निस्वनौ स्फुरन्तौ धनुर्निस्वनौ यस्य सः। स्फुरन्तौ धनुर्निस्वनौ यस्य सः स्फुरद्धनुर्निस्वनौ निस्वन कः सः? स्फुरद् पुनर्धनुर्निस्वनः सः। पुनर्धनुर्निस्वनश्च सः च पुनर्धनुर्निस्वन तत्। तत् पुनर्धनुर्निस्वन तस्य सः घनः एव घनः। सः एव पुनर्धनुर्निस्वन घनः सः एव। वस्तुगत्या अत्र किञ्चित् क्लिष्टम् अस्ति, तत् कथमिति एकवारं द्रष्टव्यं, तत् कथं वक्तव्यमिति। यतः यदि बहुव्रीहिः सर्वदा उच्यते तर्हि अग्रे गन्तुं न शक्यते। अतः पुनः स्फुरद्धनुर्निस्वनः सः एव धनुः। घनः, घनः। पुनर्धनुर्निस्वनः यः सः, सः एव घनः। सः एव सम्भाषणपूर्वपदकर्मधारयः। पुनर्धनुर्निस्वन तद्घनः। यथा एवं स्फुरद्धनुर्निस्वनः नाम सः एव घनः तद्घनः। न भवति। पुनर्धनुर्निस्वनः तद्घनः नास्ति, घनः नास्ति। न स्फुरद्धनुर्निस्वनः न, सः एव घनः तद्घनः। अनन्तरं स्फुरद्धनुर्निस्वनश्च तद् न भवति, तदेव उच्यते। तदानीं घनः विशेष्यं भवति खलु, मुख्यं भवति खलु। तर्हि तत् स्वीकृत्य आगन्तुं न शक्यते। अतः कर्मधारयोपि उत्तरपदं मुख्यमेव भवति खलु। अतः स्फुरद्धनुर्निस्वनः सः एव घनः, स्फुरद्धनुर्निस्वन तद्घनः। इत्युक्ते नलः एव घनः इति नलः एव घनः। तस्य घनस्य आशुगः ये आशुगाः तद्घनाशुगाः। तद्घा प्रगल्भा च आसौ वृष्टिश्च प्रगल्भवृष्टिः। आशुगानां प्रगल्भवृष्टिः आशुघप्रगल्भवृष्टिः। तया वृष्ट्या व्ययितः तद्वृष्टिव्ययितः। प्रगल्भा वृष्टिव्ययितः व्ययितः तस्य। तस्य अत्र निस्वनः इत्यस्य पदस्य अर्थः विस्मृतं मया। शब्दः शब्द तत्र द्वन्द्वं किमर्थम् आगच्छति इत्युक्ते धनुः भिन्नं शब्दः भिन्नः इति। ओहो स्फुरत् इत्युक्ते प्रसरन्तौ प्रसरन्तौ येन स्फुरन्तौ स्फुरन्तौ नाम अत्यन्तं मुख्यं तत्र। अवगतम्। नलः इत्युक्ते नलात् एतौ आगतौ तदेव नलः कीदृशः? नलः धनुर्विशिष्टः। हम्म। न केवलं धनुर्विशिष्टः किन्तु धनुः एवं तत् शब्दविशिष्टः सः नलः। तादृश नलः एव मेघः।
तादृशनलात्मकमेघात् ये शराणां वृष्टिः या तादृशवृष्ट्या निर्वापितः अग्निः। आम्। एकवारम् अहं पुनः वदामि समासम्। हम्म, धनु धनुश्च नश्च। निस्वनश्च हम्म, धनुर्निस्वनौ स्फुरौ पुरन्तौ। स्फुरन्तौ धनुर्निस्वनौ हम्म, स्फुरद्धनुर्निस्वनौ हम्म, आ, स्फुरद्धनुर्निस्व निस्- स्फुरद्धनु तस्मात् हा इत्युक्ते स्फुरन्तौ धनुर्निस्वनौ यस्य सः। स्फुरन्तौ धनुर्निस्वनौ यस्य सः हम्म, आ, स्फुरद्धनुर्निस्वनः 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 सः एव घनः। तत्र तत् इति पदं तदेव उच्यते। किमर्थं योजितम्? स्फुरद्धनुर्निस्वनः कः? सः। सः नाम नलः। सः आम्। नलशब्दः तत्र नास्ति, तच्छब्दः एव अस्ति। हम्म। अतः स्फुरद्धनुर्निस्वनः सः एव घनः। इदानीम् अवगतम्। स्फुरद्धनुर्निस्वन निस्वन सः एव घनः हम्म। न न, स्फुरद्धनुर्निस्वन अतः एव किं कर्तव्यं? आम्। बहुव्रीह्युत्तरं पुनः कर्मधारयः उच्यते चेत् क्लेशः। स्फुनर्धनुर्निस्वनश्च सः च इति यदि कर्मधारयः क्रियते, स्फुनर्धनुर्निस्वन तत् इति भवति। अग्रे सः एव घनः इति वक्तुं क्लेशाय भवति। अतः किं वक्तव्यं? स्फुनर्धनुर्निस्वनः यः सः, सः एव घनः इति मिलित्वा स्फुरद्धनुर्निस्वन तद्घनः इति वक्तव्यम्। अवगतम्। तेषाम् आशुगाः इत्युक्ते घनः एकमेव तस्य हा, आशुगः तस्य ये आशुगाः। तस्य तस्य ये आशुगाः। आशुगः तस्य आशुगाः। आ, प्रगल् प्रगल्भाचासौ वृष्टिः। प्रगल्भा चासौ वृष्टिः प्रगल्भवृष्टिः हम्म। एतयोः मेलनं कथम्? आशुगानां प्रगल्भवृष्टिः प्रगल्भ। आशुगानां प्रगल्भवृष्टिः स्फुरद्धनुर्निस्वन तद्घनाशुगप्रगल्भवृष्टिः तया आ, व्ययितः। तया व्ययितः स्फुरद्धनुर् स्फुरद्धनुर्निस्वन तद्घनाशुग प्रगल्भवृष्टिव्ययितस्य हम्म। तस्य व्ययितस्य इति आगच्छति। अस्तु। तेजसः आ, शिखी तेजशिखी। तेजः तेजसः नाम प्रकृते प्रतापः। आ, शिखा यस्य अस्ति इति शिखी नाम शिखा यस्य अस्ति सः अग्निः, शिखी अग्निः। तेजसः नाम प्रतापस्य अग्निः, प्रतापाग्निः। अन्यत्र तेजः नाम परप्रकाशकः तेजः, परप्रकाशकं तेजः, तस्य अग्निः। शिखी इत्युक्ते अत्र शिखी चिह्नम्। अग्निः। अग्निः। शिखी इति तत्र अमरकोशे मयूरः अपि इत्यपि भवति। आगच्छति खलु? शिखी नाम आम् अग्निरपि। आमाम्। परश्शताः। शतात् परः परश्शताः। शतात् परे परश्शताः। हम्म। आ, एकवारं पुनः वदति वा? शतात् परः। कथं शतात् शतात् परः। परे परश्शताः। शतात् परः परे परशतः। अस्तु। अत्र वितेनुः इति आ, वि इत्युपसर्गपूर्वक तनुविस्तारे। तनोति तनुविस्तारे। इत्यस्ति खलु। आम्। तनोति धातोः लिटि प्रथमपुरुष बहुवचनं। आ, ततात तेन तुः लीयते। लिट्लकार। अस्तु। हम्म। आ, अङ्गारम् इति। अङ्गारम् इत्युक्ते तत्र न्यूनी यत् अग्निः न्यूनी अङ्गारं अभवत्। नाम इदमेव कोल्। हम्म। तदेव कोल् एव। अस्तु। हम्म? हम्म। स्फुरद्धनुर्निस्वन तद्घनाशुगप्रगल्भवृष्टिव्ययितस्य सङ्गरे
निजस्य तेजशिखिनः पराशतशताः परस्यता हम्म। परश्यताः वितेनुरङ्गारमिवाशयः परे वा यशः परम अयशः आ वितेनुरङ्गारमिवायशः परे